Namaste, devotees. Shaktipeethas are the divine places where body parts of Mother Sati fell. In this video, I am going to chant a very powerful Shaktipeetha mantra. By listening to this powerful mantra for 108 times daily for 48 days, long time problems will be solved. Ill effects of negative energies will be destroyed. Mental peace will be obtained. Wishes will be granted and prosperity will be obtained. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Om Shri Shakti Peethaye Namaha. उज्जयिन्यां महाकाली पीठिक्यां पुरुहूतिका ओढ्यायां गिरिजादेवी माणिक्या दक्षवाटके। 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 उज्जयिन्यां महाकाली पीठिक्यां पुरुहूतिका ओढ्यायां गिरिजादेवी माणिक्या दक्षवाटके।